ओं नमश्चण्डिकायै देवी सर्वजगन्मातः जगदानन्दकारिणी नवाभरणपूजार्थमनुज्ञां देहि मे श्रिये। ओं ऐं ह्रीं क्लीं चामुण्डादेवी चण्डिकादेवी श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं ऐं हृदयाय नमः हृदयशक्ति श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं ह्रीं शिरसे स्वाहा शिरोशक्ति श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं क्लीं शिखादेवी षड् शिखाशक्ति श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं चामुण्डायै कवचाजहं कवचशक्ति श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं विच्चे नेत्रत्रजाजवषड् नेत्रशक्ति श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं चामुण्डादेवी अस्त्राजभट् अस्त्रशक्ति श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं महादेव्याम्बा श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं महानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं त्रिपुराम्बा श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं भैरवानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं ब्रह्मानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं अमृतानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं स्वप्रकाशानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं स्मरदीपानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं माजाम्बा श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं माजावत्यम्बा श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं विमलानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं कुशलानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं भीमानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं सुधाकरानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं मीनानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं गोरक्षानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं भोजदेवानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं प्राजापत्यानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं मूलदेवानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं रतिदेवानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं विघ्नदेवानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं हुताशनानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं समजानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं सन्तोषानन्दनाथ श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं सरस्वती ब्रह्माभ्यां नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं गौरीरुद्राभ्यां नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं लक्ष्मी ऋषिकेशाभ्यां नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं अष्टादशभुजायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं दशाननायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं अष्टभुजायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं चामुण्डादेवी चण्डिकादेवी श्रीपादुकां पूजयामि दर्पयामि नमः। गजां धेत्राहिमां संसारसर्पान् मां शरणागतं भक्त्या समर्पये तुभ्यं। प्रथमावरणार्चनं मनेन प्रथमावरणपूजनेन भगवती चण्डिका परमेश्वरी प्रीयतां योनिमुद्रजा प्रणमेत्। अथ द्वितीयाभरणम्। ओं ऐं ह्रीं क्लीं नन्दजायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं रक्तदन्तिकायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं शाकम्भर्यै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं दुर्गायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं भीमायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं भ्रामर्यै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं चामुण्डादेवी चण्डिकादेवी श्रीपादुकां पूजयामि दर्पयामि नमः। गजां धेत्राहिमां संसारसर्पान् मां शरणागतं भक्त्या समर्पये तुभ्यं। द्वितीयावरणार्चनं मनेन द्वितीयावरणपूजनेन भगवती चण्डिका परमेश्वरी प्रीयतां योनिमुद्रजा प्रणमेत्। अथ तृतीयावरणम्। ओं ऐं ह्रीं क्लीं जजायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं विजयायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं जयन्त्यै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं पराजितायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं सिंहायै नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं महिषाय नमः श्रीपादुकां पूजयामि दर्पयामि नमः। ओं ऐं ह्रीं क्लीं चामुण्डादेवी चण्डिकादेवी श्रीपादुकां पूजयामि दर्पयामि नमः। गजां धेत्राहिमां संसारसर्पान् मां शरणागतं भक्त्या समर्पये तुभ्यं। तृतीयावरणार्चनं मनेन तृतीयावरणपूजनेन भगवती चण्डिका परमेश्वरी प्रीयतां
योनिमुद्रजा प्रणमेत् अथ चतुर्थावरणम् ॐ ऐं ह्रीं क्लीं ब्रां ब्राह्म्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं मं माहेश्वर्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं गौं कौमार्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं वैं वैष्णव्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं वां वाराह्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं नां नारसिंह्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं ऐं मैन्द्रियै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे चण्डिकादेवी श्रीपादुकाम्बुजजामदर्पजां नमः ददां त्राहि मां संसारसर्पान् मां शरणागतं भक्त्या समर्पये तुभ्यं चतुर्थावरणार्चनं मनेन चतुर्थावरणपूजनेन भगवती चण्डिका परमेश्वरी प्रीयतां योनिमुद्रया प्रणमेत् अथ पञ्चमाभरणम् ॐ ऐं ह्रीं क्लीं असिताङ्गभैरवाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं रुम्रुभैरवाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं छन्दभैरवाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं क्रोधनभैरवाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं मुन्मत्तभैरवाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं कङ्कपालभैरवाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं भीं भीषणभैरवाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं संसंहारभैरवाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं चामुण्डादेवी चण्डिकादेवी श्रीपादुकाम्बुजजामदर्पजां नमः ददां त्राहि मां संसारसर्पान् मां शरणागतं भक्त्या समर्पये तुभ्यं पञ्चमावरणार्चनं मनेन पञ्चमावरणपूजनेन भगवती चण्डिका परमेश्वरी प्रीयतां योनिमुद्रया प्रणमेत् अथ षष्ठावरणम् ॐ ऐं ह्रीं क्लीं विष्णुमाजायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं चञ्चेतनायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं बुम्बुद्ध्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं निन्निद्रायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं क्षुक्षुधायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं छञ्छाजायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं संशक्त्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं तृष्णायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं क्षान्त्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं जान्त्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं लज्जायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं शान्त्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं श्रद्धायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं कान्त्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं लक्ष्म्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं धृत्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं वृत्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं स्मृत्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं दन्दजायै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं दुन्दुष्ट्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं बुम्बुष्ट्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं मात्रे नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं भ्रान्त्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं चिन्जित्यै नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं चामुण्डादेवी चण्डिकादेवी श्रीपादुकाम्बुजजामदर्पजां नमः ददां त्राहि मां संसारसर्पान् मां शरणागतं भक्त्या समर्पये तुभ्यं षष्ठावरणार्चनं मनेन षष्ठावरणपूजनेन भगवती चण्डिका परमेश्वरी प्रीयतां योनिमुद्रया प्रणमेत् ॐ अथ सप्तमाभरणम् ॐ ऐं ह्रीं क्लीं इन्द्राय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं ब्रह्मग्नये नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं यमयमाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं क्षम्निरदये नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं वृणाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं यं वाजवे नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं सोमाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं ईशानाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं आं ब्रह्मणे नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं ह्रीं शेषाय नमः श्रीपादुकाम्बुजजामदर्पजां नमः ॐ ऐं ह्रीं क्लीं चामुण्डादेवी
चण्डिकादेवी श्रीपादुकाम्बोजजामि दर्पयामि नमः दजां धेत्राहिमां संसारसर्पान्मां शरणागतं भक्त्या समर्पये तुभ्यं सप्तमावरणार्चनं मनेन सप्तमावरणपूजनेन भगवती चण्डिका परमेश्वरी प्रीयतां योनिमुद्रजा प्रणमेत् अथ अष्टमावरणम् ॐ ऐं ह्रीं क्लीं वम्भद्राज नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं संशक्त्यै नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं दण्डाज नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं खड्गाज नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं पां पाशाज नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं अंकुशाज नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं गङ्गदाज नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं त्रिशूलाज नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं पद्माज नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं चक्राज नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं चामुण्डादेवी चण्डिकादेवी श्रीपादुकाम्बोजजामि दर्पयामि नमः दजां धेत्राहिमां संसारसर्पान्मां शरणागतं भक्त्या समर्पये तुभ्यम् अष्टमाभरणार्चनं मनेन अष्टमाभरणपूजनेन भगवती चण्डिका परमेश्वरी प्रीयतां योनिमुद्रजा प्रणमेत् अथ नवमाभरणम् ॐ ऐं ह्रीं क्लीं गङ्गणपतये नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं क्षंक्षेत्रपालाय नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं वम्बटुकाय नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं यां योगिनीभ्यो नमः श्रीपादुकाम्बोजजामि दर्पयामि नमः ॐ ऐं ह्रीं क्लीं चामुण्डादेवी श्री चण्डिकादेवी श्रीपादुकाम्बोजजामि दर्पयामि नमः दजां धेत्राहिमां संसारसर्पान्मां शरणागतं भक्त्या समर्पये तुभ्यं नवमावरणार्चनं मनेन नवमावरणपूजनेन भगवती चण्डिका परमेश्वरी प्रीयतां योनिमुद्रजा प्रणमेत् ॐ महादेव्यै च विद्महे नवाक्षरयै च धीमहि तन्नश्चण्डीः प्रचोदयात् श्रीचण्डिका परमेश्वरीं साङ्गां साजुधां सवाहनां सशक्तिपतिपुत्रपरिवारसमेतां श्री चण्डिका परमेश्वरी देवताम् आवा